वसुदेव गृहे जन्म ततो वृद्धिश्च गोकुले तस्य कर्माण्यपाराणि कीर्तितान्यसुरद्विषः पूतनासु पयःपानम् सकटोच्चाटनं शिशोः तृणावर्तस्य निष्पेषः तथैव भगवत्सयोः धेनुकस्य सह भ्रातुः प्रलम्बस्य च संक्षयः गोपानां च परित्राणम् दावाग्नेः परिसर्पतः दमनं काळियस्याहेः महाहेर्नन्दमोक्षणम् व्रतचर्या तु कन्यानां यत्र तुष्टोच्युतो व्रतैः प्रसादो यज्ञपत्नीभ्यः विप्राणां जानुदापनम् गोवर्धनोद्धारणं च शक्रस्य सुरभेरधा यज्ञाभिषेकं कृष्णस्य स्त्रीभिः क्रीडा च रात्रिषु शङ्खचूडस्य दुर्बुद्धेः वधोरिष्टस्य केशिनः अक्रूरागमनं पश्चात् प्रस्थानं रामकृष्णयोः व्रजस्त्रीणां विलापश्च मधुरालोकनं ततः गजमुष्टिकचाणूर कंसादीनां जयो वधः मृतस्यानयनं सूनोः पुनः सान्दीपिनेर्गुरोः मधुरायां निवसता यदुचक्रस्य यत्प्रियम् कृतमुद्धवरामाभ्याम् युतेन हरिणा द्विजाः जरासन्धसमानीत सैन्यस्य बहुशो वधः घातनं यवनेन्द्रस्य कुशस्थल्या निवेशनम् आदानं पारिजातस्य सुधर्मायाः सुरालयात् रुक्मिण्या हरणं युद्धे प्रमथ्य द्विषतो हरेः हरस्य जृम्भणं युद्धे बाणस्य भुजकृन्दनं प्राग्ज्योतिषपतिं हत्वा कन्यानां हरणं तथा
चैद्य पौंड्रक साल्वानां दन्तवक्त्रस्य दुर्मतेः संबरो द्विविधः पीठो मुरः पंचजनादयः माहात्म्यं च वधस्तेषां वाराणस्याश्च दाहनम् भारावतरणं भूमेः निमित्तीकृत्य पाण्डवान् विप्रशापापदेशेन संहारः स्वकुलस्य च उद्धवस्य च संवादो वासुदेवस्य चाद्भुतः यत्रात्मविद्याख्यखिलाः प्रोक्ता धर्मविनिर्णयः ततो मर्त्यपरित्यागः आत्मयोगानुभावतः युगलक्षणवृत्तिश्च कलौ नृणामुपप्लवः चतुर्विधश्च प्रलयः उत्पत्तिस्त्रिविधा तथा देहत्यागश्च राजर्षेः विष्णुराधस्य धीमतः शाखाप्रणयनम् ऋषेर्मार्कण्डेयस्य सत्कथा महापुरुषविन्यासः सूर्यस्य जगदात्मनः इति चोक्तं द्विजश्रेष्ठा यत्पृष्टोऽहमिहास्मि वः लीलावतारकर्माणि कीर्तितारीह सर्वशः पतितः स्खलितश्चार्तः क्षुत्वा वा विवशो ब्रुवन् हरये नम इत्युच्चैः मुच्यते सर्वपातकात् संकीर्त्यमानो भगवानन्तः श्रुतानुभावो व्यसनं हि पुंसाम् प्रविश्य चित्तं विधुनोद्यशेषम् यथा तमोर्को भ्रमिवातिवातः वृषा गिरस्ताह्यसती रसत्कथा न कथ्यते यत् भगवानधोक्षजः तदेव सत्यं तदुहैव मङ्गलम् तदेव पुण्यं भगवद्गुणोदयम् तदेव रम्यं रुचिरं नवं नवं तदेव शश्वत् मनसो महोत्सवम्
तदेव शोकार्णव शोषणं नृणाम् यदुत्तमश्लोक यशोऽनुगीयते न तद्वचश्चित्रपदम् हरेर्यशो जगत्पवित्रं प्रगृणीत कर्हिचित् तद्ध्वांक्षतीर्थं न तु हंससेवितं यत्राच्युतः तत्र हि साधवो मलाः सवाग्विसर्गो जनताघसंप्लवो यस्मिन् प्रतिश्लोकमबद्धवत्यपि नामान्यनन्दस्य यशोऽङ्कितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः नैष्कर्म्यमप्यच्युतभाववर्जितं न शोभते ज्ञानमलं निरञ्जनम् कुतः पुनः शश्वत् अभद्रमीश्वरे न ह्यर्पितं कर्म यदप्यनुत्तमम् यशस्श्रियामेव परिश्रमः परो वर्णाश्रमाचार तपःश्रुतादिषु अविस्मृतिः श्रीधरपादपद्मयोः गुणानुवाद श्रवणादिभिर्हरेः अविस्मृतिः कृष्णपदारविन्दयोः क्षिणोत्यभद्राणि समं तनोति च सत्त्वस्य शुद्धिं परमात्मभक्तिं ज्ञानं च विज्ञानविरागयुक्तं यूयं द्विजाग्र्याः बत भूरिभागाः यच्छस्वदात्मनि अखिलात्मभूतं नारायणं देवमदेवमीशम् अजस्रभावाः भजता विवेश्य अहं च संस्मारित आत्मतत्त्वं श्रुतं पुरा मे परमर्षिवक्त्रात् प्रायोपवेशे नृपतेः परीक्षितः सदस्यऋषीणां महतां च शृण्वताम् एतद्वः कथितं विप्राः कथनीयोरुकर्मणः माहात्म्यं वासुदेवस्य सर्वाशुभविनाशनम् य एवं श्रावयेन्नित्यं यामक्षणमनन्यधीः श्रद्धावान् यो अनुशृणुयात्
पुनात्यात्मानमेव च द्वादश्यामेकादश्यां वा शृण्वन् आयुष्यवान् भवेत् पठत्यनश्नन् प्रयतस्ततो भवत्यपातकी पुष्करे मधुरायां च द्वारवत्यां यतात्मवान् उपोष्य संहितामेताम् पठित्वा मुच्यते भयात् देवता मुनयः सिद्धाः पितरो मनवो नृपाः यच्छन्ति कामान् गृणतः शृण्वतो यस्य कीर्तनात् रुचो यजूंषि सामानि द्विजोधीत्यानुविन्दते मधुकुल्याः घृतकुल्याः पयःकुल्याश्च तत्फलम् पुराणसंहितामेताम् अधीत्य प्रयतो द्विजः प्रोक्तं भगवता यत् तत्पदं परमं व्रजेत् विप्रोऽधीत्याप्नुयात् प्रज्ञाम् राजन्यो दधिमेखलाम् वैश्यो निधिपतित्वं च शूद्रः शुद्धेत पातकात् कलिमलसंहति कालनोऽखिलेशो हरिरितरत्र न गीयते ह्यभीक्ष्णम् इह तु पुनर्भगवान् शेषमूर्तिः परिपठितोऽनुपदम् कथाप्रसङ्गैः तमहमजमनन्तमात्मतत्त्वम् जगदुदयस्थितिल संयमात्मशक्तिम् द्युपतिभिः अजशक्रशङ्कराद्यैः दुरवसितस्तवम् अच्युतं नतोऽस्मि उपचितनवशक्तिभिः स्व आत्मनि उपरचित स्थिरजङ्गमालयाय भगवद उपलब्धिमात्रधाम्ने सुरऋषभाय नमः सनातनाय स्वसुखनिभृतचेताः तत्युदस्तान्यभावो अपि अजितरुचिर लीलाकृष्टसारस्तदीयम् व्यतनुतकृपयायः तत्त्वदीपं पुराणम् तमखिलवृजिनघ्नम् व्याससूनुं नतोऽस्मि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां
ద్వాదశ స్కంధే ద్వాదశోధ్యాయః. భాగవతోత్తములరా, భాగవతం యొక్క సారాంశాన్ని అంతటినీ మనం ఒక 68 శ్లోకములలో అనుసంధానం చేసుకున్నాం. భాగవతాన్ని, భాగవతం యొక్క ప్రభావమును కూడా అనుసంధానం చేసుకున్నాం. కనుక నిత్యం కనీసం ఈ ఒక్క అధ్యాయమునైనా పారాయణం చేసుకున్న వాళ్లకు భాగవతమును అంతటినీ పారాయణ చేసినటువంటి ఫలం కలుగుతుంది.